चत्वारिंशः सर्गः हनूमत्प्रेषणम्। श्रुत्वा तु वचनम् तस्य वायुसूनोर्महात्मनः उवाचात्महितम् वाक्यम् सीता सुरसुतोपमा। त्वाम् दृष्ट्वा प्रियवक्तारम् सम्प्रहृष्यामि वानरा। अर्धसञ्जातसस्येव वृष्टिम् प्राप्य वसुन्धरा। यथा तम् पुरुषव्याघ्रम् गात्रैः शोकाभिकर्षितैः संस्पृशेयम् सकामाहम् तथा कुरु दयाम् मयि। अभिज्ञानम् च रामस्य दद्या हरिगणोत्तमा। क्षिप्तामिषीकाम् काकस्य कोपादेकाक्षिशातनीम्। मनःशिलायास्तिलको गण्डपार्श्वे निवेशितः। त्वया प्रनष्टे तिलके तम् किल स्मर्तुमर्हसि। स वीर्यवान् कथम् सीताम् हृताम् समनुमन्यसे। वसन्तीम् रक्षसाम् मध्ये महेन्द्रवरुणोपमः। एष चूडामणिर्दिव्यो मया सुपरिरक्षितः। एतम् दृष्ट्वा प्रहृष्यामि व्यसने त्वामिवानघा। एष निर्यातितः श्रीमान् मया ते वारिसम्भवः। अतः परम् न शक्ष्यामि जीवितुम् शोकलालसा। असह्यानि च दुःखानि वाचश्च हृदयच्छिदः। राक्षसीनाम् सुघोराणाम् त्वत्कृते मर्षयाम्यहम्। धारयिष्यामि मासम् तु जीवितम् शत्रुसूदना। मासादूर्ध्वम् न जीविष्ये त्वया हीना नृपात्मजा। घोरो राक्षसराजोऽयम् दृष्टिश्च न सुखामयी। त्वाम् च श्रुत्वा विषज्जन्तम् न जीवेयम् अहम् क्षणम्। वैदेह्यावचनम् श्रुत्वा करुणम् साश्रुभाषितम्। अथाब्रवीन्महातेजा हनुमान् मारुतात्मजः। त्वच्छोकविमुखो रामो देवि सत्येन ते शफे। रामे दुःखाभिभूते तु लक्ष्मणः परितप्यते। कथञ्चिद् भवती दृष्टा न कालः परिशोचितुम्। इमम् मुहूर्तम् दुःखानाम् अन्तम् द्रक्ष्यसि भामिनी। तावुभौ पुरुषव्याघ्रौ राजपुत्रावरिन्दमौ। त्वद्दर्शनकृतोत्साहौ लङ्काम् भस्मीकरिष्यतः। हत्वा तु समरे क्रूरम् रावणम् सह बान्धवम्। राघवौ त्वाम् विशालाक्षि स्वाम् पुरीम् प्रापयिष्यतः। यत्तु रामो विजानीयात् अभिज्ञानमनिन्दिते। प्रीतिसञ्जननम् तस्य भूयस्त्वम् दातुमर्हसि। साब्रवीद्दत्तमेवेति मयाभिज्ञानमुत्तमम्। एतदेव हि रामस्य दृष्ट्वा मत्केशभूषणम्। श्रद्धेयम् हनुमन् वाक्यम् तव वीर भविष्यति। सतम् मणिवरम् गृह्य श्रीमान् प्लवगसत्तमः। प्रणम्य शिरसा देवीम् गमनायोपचक्रमे। तमुत्पादकृतोत्साहम् अवेक्ष्य हरिपुङ्गवम्। वर्धमानम् महावेगम् उवाच जनकात्मजा। अश्रुपूर्णमुखी दीना बाष्पगद्गदया गिरा। हनुमन् सिंहसङ्काशौ भ्रातरौ रामलक्ष्मणौ। सुग्रीवम् च सहामात्यम् सर्वान् ब्रूह्याह्यनामयम्। यथा च स महाबाहुः माम् तारयति राघवः। अस्माद्दुःखाम्बुसंरोधात् त्वम् समाधातुमर्हसि। इमम् च तीव्रम् मम शोकवेगम् रक्षोभिरेभिः परिभत्सनम् च। भ्रूयास्तु रामस्य गतः समीपम् शिवश्च ते द्वास्तु हरिप्रवीर। स राजपुत्र्या प्रतिवेदितार्थः कपिकृतार्थः परिहृष्टचेताः। अल्पावशेषम् प्रसमीक्ष्य कार्यम् दिशंस्युदीचीम् मनसा जगाम। इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये
चतुर्विंशतिसहस्रिकायां संहितायां सुन्दरकाण्डे हनुमत्प्रेषणं नाम 40 सर्गः।